गणेशपुराणं क्रीडाखण्ड त्रिचत्वारिंशोऽध्यायः ढुण्डिराजमाहात्म्यम्। गृत्समद उवाच विजिते तु गणेशेन दैत्ये तस्मिन् दुरासदे दिक्पालामुनयश्चैव शशि सूर्यो गुरुकविः प्रशशंतुर्देवदेवं दुरासदरिपुं विभुं श्रुतिस्मृति कृतो मार्गः स्थापितो निहितोऽसुरः स्थापना च कृतास्माकम् अशक्तानां दुरासदे त्वमेव सृजसे विश्वं त्वमेव फलदायकः समः सर्वेषु भूतेषु कर्मभिर्न च लिप्यसे त्वदाश्रया चतुर्वर्णा जन्तवश्च त्वदाश्रयाः गवेषयंश्च नानार्थास्तत्तत्कर्मणि योजयन् गवेषणे ढुण्डिरयं धातुरुक्तमनीषिभिः स आस्ते ढुण्डिरित्येव संज्ञा राजोत्तरास्तु च तव यद्दर्शनं पूजा ध्यानं स्मरणमेव च धर्मार्थकाममोक्षाणां साधनं पुत्रपौत्रदम् इत्युक्त्वा पुपूजुस्ते मुं मन्दारैश्च शमीदलैः दूर्वाङ्कुरैर्हरिद्भिश्च श्वेतैश्च कुसुमैरपि नानापक्वान्ननैवेद्यैः फलैर्बहुविधैरपि रत्नाम्नानिचयैव प्रभोजनस्थमाप्तोषयन् एवं ते पूजिता सर्वे सप्तावरणरूपिणः स्थिता वाराणसीं त्रातुं षट्पञ्चाशत् विनायकाः एकपञ्चमुखस्तत्र विश्वेशद्वारि तिष्ठति अन्ये च भिन्ननामानो व्याप्य वाराणसीं स्थिताः स्थिते विश्वेश्वरे तत्र सर्वे तत्रैव संस्थिताः आचन्द्रं स्वाधिकारेषु ब्रह्माद्या मुनयोऽखिलाः अकुर्वन् सर्वकर्माणि सर्वे लोका यथा पुरा इति ते सर्वमाख्यातं कीर्ते पृष्टं हि यत्त्वया ढुण्डिराजस्यावतारो धर्मकामसुखप्रदः दिवोदास बहिर्भावं कथयिष्येऽधुना तव दिवोदास बहिर्भावं कथयिष्येऽधुना तव इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते ढुण्डिराजाख्यानं नाम 43 अध्यायः।